ओ अचिन्त्या व्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः। श्री राम जय राम जय जय राम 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 श्री राम जय राम जय जय राम। सर्वेभ्यो नमो नमः। अयि भौमित्राणि अस्माकं चर्चा सूर्य सूर्य सिद्धान्तस्य स्पष्टाधिकारे श्री शीघ्रोच्च मंदोच्च एतेषाम् एतयोः फलयोः प्रसंगे तत्र चर्चा प्रचलति। तर्हि तेषां प्रभावः तु अस्माभिः पूर्वमेव श्रुतं। पूर्वापरा गति यथा भवति ग्रहाणां पूर्वाभिमुखी गति यथा ग्रहाणां भवति तत्र कारणभूतः भवति शीघ्रोच्च मंदोच्च नामक स्थानं। तर्हि शीघ्रोच्च मंदोच्च नामक स्थानस्य आधारेण कथं ग्रहस्य वास्तविकी स्थितिः विज्ञाय कथं संस्काराः क्रियन्ते तद्विषये चर्चा अस्माकं प्रचलति। अयि भो मित्राणि अत्र किं प्रचलति। अत्र मध्यमाधिकारात् अहर्गण अनुपातेन अस्माभिः मध्यमग्रहाणां साधनं प्राप्तं। यदा मध्यमग्रहाणां साधनम् अस्माभिः कृतं सम्पादितं तदा मध्यमग्रहः तु वास्तविकग्रहः न भवति। मध्यमग्रहः तु अहर्गण अनुपातेन आगतः यन्त्रवत् कार्यं करोति। मध्यमग्रहः यथा यन्त्रं चालयति निश्चित काले निश्चितावधौ निश्चिता गति प्रत्येकस्मिन् दिने तद्वदेव गति तस्य भवति यन्त्रवत् कार्यं करोति। यदि तत्र तथा नास्ति इत्युक्ते स्पष्टग्रहाः ये वर्तन्ते तत्र तथा न वर्तन्ते। तत्र ते प्रभाविताः भवन्ति स्थितिवशात् परिस्थितिवशात् कक्षावशात् शीघ्रोच्च मंदोच्च वशात्। तदा किम उच्यते एतस्मिन् विषये। तदा उच्यते यत् मध्यम ग्रहाः तु अहर्गण अनुपातेन आगताः। मध्यम ग्रहाः अहर्गण अनुपातेन आगताः। तर्हि स्पष्टग्रहाणां कृते केचन संस्काराः क्रियमाणाः वर्तन्ते। ते संस्काराः कथं भवन्ति तद्विषये अत्र उपस्थापनीयम्। एकवारं रिकॉर्डिंग ऑफ करोतु। अत्र किं तत्र भवति स्पष्टग्रहाणां कृते केचन संस्काराः अत्र सूर्यसिद्धान्तेः उक्ताः। तर्हि कथं संस्काराः क्रियन्ते कस्य संस्कारः क्रियते कुत्र संस्कारः क्रियते एतेषां प्रश्नानां समाधानाय अग्रे चलामः।
तर्हि सर्वादौ ज्या साधनम् अस्माभिः ज्ञातं, ज्या साधनं विज्ञाय, तर्हि ज्या तु चापस्य आधारेणैव ज्यायाः मानम् अस्माभिः प्राप्यते। तत्रैव ज्यामानेन यदि चापस्य ज्ञानं कथं भवेत् तत्रैव तस्मिन् विषये अपि चर्चा जाता। दिने तस्मिन् विषये अपि अस्माभिः श्रुतं। यदि चाप आधारेण ज्यायाः ज्ञानं भवितुमर्हति तदा ज्या आधारेण अपि चापस्य ज्ञानं भवितुमर्हति, तदपि अस्माभिः श्रुतं। तर्हि परमाक्रान्तिज्यायाः विषये अपि अस्माभिः आस्वादितम्। अधुना अद्य तर्हि तर्हि यः कोऽपि संस्कारः मध्यम ग्रहेषु क्रियते तस्य साधनं कथं भवति तद्विषये अद्य चर्चा करणीया। सर्वादौ अस्माकं पार्श्वे अपेक्षित साधनं किं वर्तते? अपेक्षित साधनं वर्तते सर्वादौ उच्च नामक स्थानं। लिखतु टिप्पणी पुस्तिकायाम्। उच्च नामक स्थानं तत्र अपेक्षितं वर्तते। यदि उच्चः अस्ति तदा उच्चस्य आधारेणैव अन्येषां ग्रहाणां साधनं भवितुमर्हति। तदा उच्च नामक स्थानं द्विधा, उच्च नामक स्थानं द्विविधं भवति उच्च नामक स्थानम्। अत्र सर्वादौ उच्च नामक स्थानम् अपेक्षितं। तदनन्तरं यदा उच्च नामक स्थानम् अस्माकं पार्श्वे अस्ति तदा उच्च तु द्विधा उच्चः। प्रथमः उच्चः भवति मन्दोच्चः, अपरः उच्चः भवति शीघ्रोच्चः। मन्दोच्चः शीघ्रोच्चः द्विधा उच्चः, परन्तु शमेषाम् उच्चं द्विधा न भवति। शमेषां ग्रहाणाम् उच्चं द्विधा न भवति। केषाञ्चन ग्रहाणां कृते उच्चः केवल मन्दोच्चः एव भवति, शीघ्रोच्चः न भवति। शमेषां ग्रहाणां शीघ्रोच्चं न भवति, शीघ्रोच्च नामक स्थानं नास्ति। तदा केषां कृते शीघ्रोच्च नामक स्थानं नास्ति तदा टिप्पणी पुस्तिकायां लिखतु। सागर टिप्पणी पुस्तिकायां लिखतु। केषां ग्रहाणां शीघ्रोच्च नामक स्थानं नास्ति? सूर्यचन्द्रयोः कृते, सूर्यः चन्द्रः अनयोः कृते केवल मन्दफल संस्कारः, अतः केवल मन्दोच्चः एव अस्ति। सूर्यस्य मन्दोच्चः अस्ति, चन्द्रस्य मन्दोच्चः अस्ति। अन्येषां ग्रहाणां शीघ्रोच्चमपि अस्ति, मन्दोच्चमपि अस्ति। अतः सर्वादौ सूत्रोऽयं मनसि निधाय एव अग्रे गन्तुं शक्नुमः। पुनः एकवारं वदामि, सूर्यचन्द्रयोः केवल मन्दोच्चः भवति, शीघ्रोच्चः न भवति सूर्यचन्द्रयोः कृते। अनेनैव कारणेन सूर्यचन्द्रयोः वक्रतां कदापि न भवति। तत्रापि कारणं सूर्यचन्द्रयोः कदापि वक्तृत्वं न भवति। यदि कुत्रापि व्यवहारे कोऽपि प्रश्नः क्रियते चेत् यदा सूर्यचन्द्रयोः वक्रत्वं किमर्थं नास्ति, तयोः कृते कारणं किम्? यदि भवेद्भिः उच्यते सूर्यस्य पिण्डं महत्वात्, अतः स्वल्पमेव अपकर्षणं, चन्द्रबिम्बः स्वल्पतया अस्ति अतः बहु अपकर्षणं। यदि आकर्षणेन अल्प आकर्षणेन बहु अपकर्षणेन यदि संस्कारः क्रियते तदा चन्द्रस्य कृते तो शीघ्रोच्च संस्कारः अपि अपेक्षितः। परन्तु आकृतिदृष्ट्या वक्रत्वस्य ज्ञानं न भवति। अत्र ध्यानेन पश्यन्तु मित्राणि। तर्हि आकृति नाम बिम्बस्वरूपं सूर्यस्य महद् वर्तते, चन्द्रबिम्बस्य स्वरूपं स्वल्पं वर्तते। तदा स्वल्पेन चन्द्रबिम्बेन किं क्रियते?
तत्र बहु अपकर्षणं तत्र भवति चन्द्रबिम्बे, परन्तु सूर्यबिम्बं महत् बिम्बं वर्तते। तेनैव कारणेन तत्र स्वल्पमेव अपकर्षणम्। अतः अनयोः आधारेण वक्रत्वस्य निषेधः भवति इति वक्तुं न शक्यते। तर्हि वक्रत्वं किमर्थं न भवति? अनयोः स्थितिः यथा अस्ति, अनयोः कक्षा भूदृष्ट्या यथा अस्ति, तद एव कारणं तत्र भवति। अनयोः शीघ्रोच्चं न भवति, सूर्यस्य शीघ्रोच्चं न भवति, चन्द्रस्य अपि शीघ्रोच्चं न भवति। तेनैव अनयोः वक्रत्वं कदापि न भवितुम् अर्हन्ति। तदा अग्रे अग्रे किं? भौमादि पंचताराग्रहाणां कृते किं? भौमादि पंचताराग्रहाणां कृते शीघ्रोच्च अपि संस्कारः, मंदोच्च अपि संस्कारः। अनयोः संस्कारयोः गणना तत्र कर्तव्या। पुनः एकवारं, भौमादि पंचताराग्रहः इत्युक्ते भौमः, बुधः, जीवः, शुक्रः, शनि, एतेषां चतुर्णां कृते शीघ्रोच्च संस्कारः अपि अपेक्षितः, मंदोच्च संस्कारः अपि अपेक्षितः। अत्र एतेषां कृते शीघ्रोच्च नामक संस्कारः अस्ति। पृथक्तया शीघ्रोच्च नामक संस्कारः सूर्यचन्द्रयोः न भवति, परन्तु भौमादि पंचताराग्रहाणां कृते शीघ्रोच्च संस्कारः कर्तव्यमेव। तेनैव कारणेन भौमादि पंचताराग्रहः वक्रतां याति। तेनैव कारणेन भौमादि पंचताराग्रहः वक्रतां याति। एतेषां तद्वतेव ज्ञानं, परन्तु पातानां ज्ञानं कथं? पातानां तदा अस्मिन् प्रसंगे उच्यते, पातः तु समेषां ग्रहाणां भवत्येव। चन्द्रस्य पातः, भौमस्य पातः, एवमेव चन्द्रादारभ्य शनि पर्यन्तं सर्वेषां ग्रहाणां पातस्थानानि भवन्ति। परन्तु ग्रहण प्रसंगे वा जन्म कुंडल्याम स्थापने केवल व्यवहारिक दृष्ट्या चंद्रपातः एव स्वीक्रियते। चंद्रपातः नाम सूर्य यस्मिन् वृत्ते भ्रमति तस्य नाम भवति क्रांतिवृत्तम्। चंद्रः यस्मिन् वृत्ते भ्रमति तस्य नाम भवति चंद्रविमंडलम्। क्रांतिवृत्त चंद्रविमंडलयोः संपातौ भवतः, पूर्वेपि संपातः, पश्चिमेपि। अत्र पश्यन्तु एकवारम्। अत्र पश्यन्तु, एतद् वृत्तं भवति विमण्डलं, चन्द्रविमण्डलम्। अत्र श्वेतवर्णीयः चन्द्रः अत्र गम्यमाना भवति। चन्द्रः अस्मिन् वृत्ते गच्छति। अत्र भवति सूर्यः, माणकरत्नम् अत्र धारितं, यतोहि तस्य सम्यक् ज्ञानाय अयं कल्पः अपेक्षितः खलु। अत्र दक्षिणे मम दक्षिणं यद् वर्तते, भवता दक्षिणं वा वामं, कोऽपि वक्तुं शक्यते। मम दक्षिणं यद् वर्तते, श्वेतवर्णीय ओप्पल नामक रत्नं मया तज्जन्यां धारितं। यतोहि शुक्रस्य उपरत्नोऽयं, रत्नं नास्ति, उपरत्नमस्ति। यदा बागबान् चलचित्रम् आगतं, तत्र अमिताभ बच्चन अभिनेतायाः तज्जन्याम् एतद् रत्नम्, एषः रत्नः धारितः। तत्र तेनैव कारणेन बहु महर्ग वर्तते अत्र, वेरी कोस्ट ऑफ द ओप्पल स्टोन। तर्हि उपरत्नं वर्तते शुक्रस्य, चन्द्रस्य अपि। अत्र मम दक्षिणं वर्तते। आचार्याः, तर्हि तत्र एकवारम् उच्यतां, मम यद् दक्षिणं वर्तते, भवतः तद् वामं वा दक्षिणं?
आम् तर्हि भवता कृते यद् चित्रं मया दृष्टं वा चलचित्रं मया दृष्टं तत्र श्वेतवर्णीयरत्नं कस्यां दिशि दक्षिणे वा वामे? मम वामभागे अस्ति। वामे, अस्तु समीचीनं। वामे तद्वदेव ह्यस्तन दिने यद् चित्रम् अस्माभिः दृष्टं तत्र दोषः मया अनुभूतः, तद्विषये उपस्थापयामि। वस्तुतः इति मम सामर्थ्यं नास्ति, तत्त्वामृत टीकायां कुत्रचित् दोषः अस्ति इति मम सामर्थ्यं नास्ति, परन्तु भगवत्कृपया यत्किमपि मया अनुभूतं तद् उपस्थापयामि। सर्वादौ अत्रैव पश्यामः। अत्र श्वेतवर्णीय चन्द्रः, शुक्लवर्णीयः चन्द्रः यस्मिन् वृत्ते भ्रमति तस्य नाम भवति चन्द्रविमण्डलं। यस्मिन् वृत्ते सूर्यः भ्रमति तस्य नाम भवति क्रान्तिवृत्तम्। अनयोः सम्पातौ भवतः पूर्वे अपि मेलनं, पश्चिमे अपि मेलनम्। अत्र पश्यन्तु, अत्र अपि मेलनम् अस्ति, अत्र अपि मेलनम्। अनेन पश्यतु, अत्र अपि मेलनम् अस्ति, अत्र अपि। अत्र पूर्वस्यां दिशि यद् मेलनं, चक्राणां मेलनं, न तु बिम्बयोः मेलनम्। अत्र ध्यातव्यम्। अत्र वृत्तानां मेलनं, यस्मिन् वृत्ते सूर्ये भ्रमति तस्य वृत्तस्य, यस्मिन् वृत्ते भ्रमति चन्द्रः तस्य वृत्तस्य, अनयोः मेलनं भवति। पूर्वस्यां भवति तस्य संज्ञा राहु इति। पश्चिमायां यत्र मेलनम् अस्ति तस्य संज्ञा भवति केतु इति। अनयोः मेलनम् इत्यस्य नामकरणम् अत्र दीयते सम्पातस्थानं। सम्यक् पातः इति पातः। सम्यक् पातः नाम क्रान्तिवृत्तेन सह चन्द्रविमण्डलस्य पूर्वस्यां पश्चिमायां दिशि यः पातः, यौ पातौ भवतः पूर्वस्यां यः पातः तस्य कृते राहु इति संज्ञा, पश्चिमायां तस्य कृते केतु इति संज्ञा। तर्हि अनयोः मार्गी भवति न वा, अनयोः स्थितिः मार्गी भवति न वा अनयोः मार्गत्वं या वक्रत्वं भवति न वा? पातानां कृते तो शीघ्रोच्च नामक स्थानम् अस्ति न? पातानां कृते, अरे राहु केतु के लिए कहाँ ही शीघ्रोच्च मंदोच्च होता है? एतयोः कृते, राहु केतवश्च कृते वा पातानां कृते कदापि मंदोच्च शीघ्रोच्च नामक स्थानं नास्ति। शीघ्रोच्च मंदोच्च नामक स्थानं पातानां कृते नास्ति। अतः राहु केतवश्च तयोः कृते शीघ्रोच्चः नास्ति, मंदोच्चः नास्ति। परन्तु तेषां गति कथं भवति तदा अत्र अस्मिन् विषये उच्यते। अत्र पश्यन्तु एकवारम्। अत्र कङ्कणद्वयं मया स्वीकृतं। सा वचनं स्वीकृत्य एव कङ्कणं ददाति तर्हि अत्र आर्टिफिशियल् दीयते, तर्हि स्वर्णं कृत्वा यदि दास्यति चेत् तदेव दास्यामि। आचार्य, अस्माकम् अनुभवः तथा एव अस्ति। तदेव कर्तव्यम्। अत्र पश्यन्तु, पूर्वस्यां दिशि पातः यः अस्ति तस्य संज्ञा भवति राहु इति। पश्चिमायां यः पातः तस्य संज्ञा भवति केतु। तर्हि अन्येषां ग्रहाणामपि पातः अस्ति। यदि अत्र चन्द्रस्य स्थाने क्रान्तिवृत्तं तु तत्रैव भवति, क्रान्तिवृत्तं तु तत्रैव भवति, परन्तु चन्द्रविमण्डलस्य स्थाने भौमविमण्डलं स्वीक्रियते। वस्तुतः एतावत् वृत्तानि भवन्ति। अतः अत्र चरराशिक अनुपात तत्र 3 डायमेंशन इत्यस्य स्थापनं कर्तुं न शक्नुमः। वस्तुतः समीपे भूत्वा एव तस्य ज्ञानं भवितुमर्हति, तदपि प्रयासः मया क्रियते। अत्र विमण्डलम् अस्ति, अत्र भौमविमण्डलम् अस्ति,
अत्र क्रांति वित्तम, क्रांति वित्ते भ्रमति सूर्यः। हाँ जी सागर जी, अनम्यूट कृत्वा वदतु। क्रांति वित्ते कः वदति, कः गच्छति? क्रांति वित्ते कः गच्छति? क्रांति वित्ते भ्रमति सूर्यः, तदा क्रांति वित्ते कः गच्छति? भीतिमान अस्ति वा? अरे भाई, राशि चक्कर में सूर्य घूमता है तो क्रांति वित्त में कौन घूमता है? अनम्यूट करिए, म्यूट करिए। हाँ जी राकेश जी, क्रांति वित्ते सूर्य भ्रमति, क्रांति वित्ते सूर्य भ्रमति, क्रांति वित्त में सूर्य घूमता है, तदा क्रांति वित्ते कः कः भ्रमति? केतु। अरे गधा, अरे सूर्य ही तो घूमेगा, और कौन घूमेगा? तुम थोड़ी ना घूमोगे। ध्यान दो बात की ओर। भीतिमान हो जाते हैं, पास में बैठे हैं, जानते हैं कि मार पड़ जाएगी। अस्तु, आधा तो वैसे ही भूल जाता है मार के डर से। अत्र पश्यन्तु, अत्र क्रांति वित्ते सूर्य भ्रमति, भौम भौमः मंगलः भौम विमंडले भ्रमति, अनयोः पूर्वस्यां दिशि वृत्तयोः मेलनम्। अनयोः बिम्बयोः मेलनं नास्ति, अनयोः वृत्तयोः मेलनम्। क्रांतिवृत्त चंद्र भौम विमंडल, अनयोः वृत्तयोः पूर्वस्यां दिशि मेलनमस्ति, तस्य संज्ञा भवति पूर्वीपातः। पूर्वीपातः भौमस्य पूर्वीपातः, पश्चिमायां पश्चिमे भौमपातः। एवमेव बुधस्य अपि क्रांतिवित्तं यत्र अस्ति तत्रैव क्रांतिवित्तं, क्रांतिवित्ते परिवर्तनं नास्ति। एकवारं मया ग्रहाणां कक्षायाः कृते किञ्चित् 3 डायमेंशन वीडियो आसीत्, तद् मया प्रेषितं, तदपि द्रष्टव्यं। पुनः एकवारम् अवलोक्य प्रेषयामि, तदपि दर्शनीयं। ग्रहाणां कक्षा कथं ग्रहाः चलन्ति तद्विषये चलचित्रं वर्तते, किञ्चित् लघु मिनिट् द्वयात्मकं वा सार्धद्विमिनिटात्मकम्। अत्र पश्यन्तु, इतः आरभ्य अत्र भवति विमण्डल क्रांतिवृत्तयोः पूर्वस्यां पश्चिमायां दिशि सम्पातौ भवतः। चन्द्रस्य पूर्वस्यां दिशि यः पातः तस्य नाम भवति राहु, पश्चिमायां यः पातः अस्ति तस्य नाम भवति केतु। तद् अनयोः कृते राहुकेतुश्च संज्ञा चन्द्रपातानां कृते, पातयोः कृते। परन्तु भौमस्य यः पूर्वस्यां दिशि मेलनम् अस्ति, भौमस्य नाम भौमवृत्तस्य, भौमस्य नास्ति, भौमः यस्मिन् वृत्ते भ्रमति तस्य वृत्तस्य, सूर्य यस्मिन् वृत्ते भ्रमति तस्य वृत्तस्य, अर्थात् क्रांतिवृत्त चन्द्रविमण्डलयोः पूर्वस्यां दिशि पातः यः अस्ति तस्य नाम भवति पूर्वी भौमपातः, पश्चिमायां यः अस्ति तस्य संज्ञा भवति पश्चिमी भौमपातः। अत्र पश्यन्तु, अनयोः कङ्कणयोः एकस्मिन् अपरः मया स्थापितः। अत्र केवलं सम्मुखे दर्शनेन केवल एक स्थानस्य एव दर्शनमस्ति, पश्चिमायां यद् स्थानमस्ति तस्य दर्शनं नास्ति। तेनैव मेषादौ यदा सूर्ये भवति तदा दिनरात्रौ समानौ। एवमेव पश्चिमायां यदि सूर्य अस्ति, अर्थात यदा सायं तुलायां यदि सूर्य अस्ति तद्वतेव दिनरात्रौ समानौ भवतः। केवल एकस्य यदि 3 डायमेंशन क्रियते तदा एवं कर्तुं शक्नुमः, एवं कर्तुं शक्नुमः, तदा अत्रापि मेलनम् अत्रापि। परन्तु यदि 2 डायमेंशन एव अत्र चित्रे 2 डायमेंशन एव अत्र अस्माभिः दृश्यते, पूर्वस्यां सम्पातः तु दृश्यते, पश्चिमायां यः सम्पातः अस्ति तस्य दर्शनं नास्ति। अतः तेनैव अत्र किं क्रियते, द्वयोः समानान्तरवृत्तयोः द्वौ स्थाने मेलनं भवतः।
द्वयोः वृत्तयोः द्वयोः समानांतर वृत्तयोः। समानांतर नाम यदि पूर्वतः पश्चिमायां दिशि यद् वृत्तमस्ति ततः समीपे पूर्वस्यां पश्चिमायाम् अपरवृत्तः यः वर्तते तयोः समानांतर इति संज्ञा। अरे जो यहाँ से उधर गया और फिर यहाँ से भी उधर गया, यहाँ से भी उधर, ये सब समानांतर है। जो यहाँ से यहाँ गया और यहाँ से यहाँ गया वो समानांतर नहीं। अतः क्रांतिवृत्तम यतो हि सूर्य पूर्वस्यां दिशि गच्छति, अतः पूर्वापरवृत्तम अस्ति। चंद्र चंद्रः अपि पूर्वस्यां दिशि गच्छति। अन्ये ग्रहाः सर्वे पूर्वस्यां दिशि गच्छन्ति एव। प्रागतित्वम् अत्र अस्माभिः मध्यमाधिकारे एव पठितं। प्रागतित्वं मतस्तेषां भगणैः प्रत्यहङ्गति परिणावसाद् भिन्ना तद्वशाद् वा निमुञ्च। अत्र भौमादिग्रहाः पूर्वस्यां दिशि गच्छन्ति इति अस्माभिः ज्ञातं। तदा अनेनैव कारणेन एतेषां ग्रहाणां कक्षा सूर्यादिग्रहाणां कक्षा पूर्वापरा एव, न तु दक्षिणोत्तरा। कक्षा तु पूर्वापरा एव, पूर्वापरा एव अस्ति। तेनैव पूर्वापरा पूर्वाभिमुखी गमनं भवितुमर्हति। यदि ग्रहाणां कक्षा दक्षिणोत्तरा भवति चेत् तदा ग्रहाणां गतिः तु दक्षिणोत्तरा एव। परन्तु पातवशात् दक्षिणोत्तरे गमनं भवति इति अस्माभिः श्रुतमेव। यतो हि ग्रहाणां द्विधा गतिः अस्मिन् प्रसङ्गेऽस्मिन्, पूर्वापरा गतिः दक्षिणोत्तरा गतिः च। पूर्वापरा गतिः तस्य कृते कारणभूतः भवति शीघ्रोच्च मन्दोच्च नामक स्थानं। दक्षिणोत्तरा गतिः भवति तत्र कारणं भवति पात नामक स्थानं। पातः दक्षिणोत्तरे प्रेषयति, परन्तु बुध शुक्रयोः कृते पृथक् व्यवस्था। बुध शुक्रयोः कृते शीघ्रोच्च नामक स्थानमेव दक्षिणोत्तरे प्रेषयति, न तु पातः इति मध्य स्पष्टाधिकारे सप्तमे षट् श्लोकात् नवम श्लोक पर्यन्तं तत्र तस्मिन् विषये चर्चा जाता। अतः पुनः एकवारं पातस्य कार्यम् अस्ति दक्षिणोत्तरे गमनं। तर्हि दक्षिणोत्तरे अपि गतिः अस्ति इति अस्माभिः श्रुतं। दक्षिणोत्तरे गतिः नास्ति, परन्तु क्रांतिवित्तात् चंद्रादिग्रहाणां विमण्डलानि तु दक्षिणोत्तरे एव भवन्ति। ध्यानेन शृण्वन्तु मित्राणि। ग्रहाणां कक्षा तु पूर्वापरा अस्ति, परन्तु पूर्वापरा भूत्वापि यथा कङ्कणद्वयं मया स्थापितं, वृत्तद्वयम् अत्र मया स्थापितम्, अत्र क्रांतिवृत्तम्, अत्र विमण्डलम्। अत्र चिन्तयन्तु, अत्र षड् वृत्तानि यत्र भवन्ति, क्रांतिवृत्तात् अतिरिच्य षड् वृत्तानि षड् विमण्डलानि यत्र सन्ति इति संकल्पयतु। तदा किं ध्यातव्यम्? अत्र ध्यातव्यं वर्तते ग्रहाणां कक्षा तु पूर्वापरा, परन्तु अत्र पश्यन्तु अन्तरमस्ति दक्षिणोत्तरे। किमर्थं? क्रांतिवृत्तात् यावत् उत्तरे चन्द्रः, यावत् दक्षिणे चन्द्रः। अत्र पश्यन्तु, तर्हि विक्षेपः कथं भवति? कथं चन्द्रः उत्तरे अपि भवति वा दक्षिणे अपि भवितुमर्हन्ति? तत्र कारणं किम्? अत्र पश्यन्तु एकवारं ध्यानेन। अस्मिन् कङ्कणे पश्यन्तु, अत्र क्रांतिवृत्तः, एतद् क्रांतिवृत्तम्। अरे सागर जी, आपने देखो भाई, कहाँ देख रहे हो? ऊपर नहीं है, सामने है। ये क्या है? क्रांतिवृत्त है, सूर्य इसमें घूमता है। ये चंद्र का विमंडल है, चंद्रमा इसमें घूमेगा। सूरज से जितना उत्तर में चंद्रमा होगा उतना ही उसका विक्षेप होगा, इसी से ग्रहण बनेगा। इसको नहीं पता होगा तो ग्रहण नहीं ज्ञान होगा। अतः क्रांतिवृत्तस्य विमंडलस्य ज्ञानं विना कदापि ग्रहणस्य साधनं कदापि भवितुं नार्हन्ति। अतः तद् ज्ञानम् अपेक्षितम्, एतस्य ज्ञानम्। अत्र पश्यन्तु, हाँ जी, अत्र एव पश्यन्तु, क्रांतिवृत्तम् एतद् वर्तते।
एतद् भवति चन्द्रविमण्डलं। क्रान्तिवृत्तं तु उत्तरे उत्तरे भवदपेक्षया वदामि। भवता यद्दिष्टं तद् मया उपस्थाप्यम्। क्रान्तिवृत्तं भवति उत्तरे, चन्द्रविमण्डलम् अस्ति दक्षिणे। स्पष्टं? हाँ, तदा अधः पश्यतु। क्रान्तिवृत्तम् अस्ति उत्तरे, चन्द्रविमण्डलम् अस्ति दक्षिणे, परन्तु अधः किं पृथक् स्थितिः अस्ति पश्यन्तु। क्रान्तिवृत्तम् अस्ति दक्षिणे, चन्द्रविमण्डलम् अस्ति उत्तरे, अतः इति स्पष्टमस्ति न वा? हाँ जी, माधवन महोदयः, तर्हि अनम्यूट् स्पष्टमस्ति? स्पष्टमस्ति। अत्र एतासु षट् राशिषु यदि चन्द्रः अस्ति चेत् तदा चन्द्रः दक्षिणे, अतः चन्द्रस्य विक्षेपः अपि दक्षिणे। यदि अस्मिन् भागे नाम उत्तरे ये षड् राशयः वर्तन्ते, यदि तासु षड् राशिषु यदि चन्द्रः अस्ति तदा चन्द्रस्य विक्षेपः उत्तरी। विक्षेपः नाम, ध्यान से सुनिए, विक्षेप क्या है? विक्षेप है ग्रह बिंब का और क्रांतिवृत्त का दक्षिणोत्तर का अंतर। यदि ग्रह यहाँ है जहां पात है, हाँ जी, जहां पात है का मतलब यहीं पर ग्रह है, यहीं पर सूरज है, यहीं पर चंद्रमा है। चंद्रमा अपनी कक्षा में है, वस्तुतः चंद्र स्वकक्षायां, सूर्य अपि स्वकक्षायां। अन्यो अभेदः, अन्यो वृत्तयोः अभेदः अत्र अस्ति। यदि अत्रैव राहु स्यात् तदा किमस्ति? तदा ग्रहणमस्ति। यदि सूर्यचन्द्रयोः स्थितिः अत्र अस्ति तदा राहु तस्य स्थितिः अत्र नास्ति। अत्र पश्यन्तु एकवारं, पुनः चिन्तयन्तु। राहु केतुवत् जन्म पत्रिकां दृष्ट्वा कथं वक्तुं शक्यते यत् एतस्य ग्रहणे एव जन्म अस्ति? केवल जन्म पत्रिकां दृष्ट्वा कथं वक्तुं शक्यते एतस्य जन्म ग्रहणे? तद्विषये किञ्चित् अत्र ब्रवीमि वर्तते। यतोहि यदि तस्य महत्त्वं यदि ज्ञायते चेत् तदा स्मरणे गच्छति एव। अरे हमको पता होगा क्या वैल्यू है इसका, तो काहे कूड़े में फेंकेंगे? तो तद्वत् अत्र मया किम् उक्तम्? हाँ जी आचार्याः, अहं कुत्र अस्मि? ये पात सूर्यचन्द्रयोः स्थितिः द्वारा तिथीनां ज्ञानं भवति। अत्र पश्यन्तु एकवारं। सूर्यः अत्र अस्ति, चन्द्रः अत्र अस्ति, अनयोः मध्ये अन्तरमस्ति। अनयोः मध्ये अन्तरमस्ति। यदि 12 अंशानां तदा तस्य संज्ञा भवति प्रतिपदा तिथि। अद्य पूर्णिमा वर्तते। पूर्णिमायां किं स्थितिः वर्तते? पूर्णिमायां यत्र सूर्यक्रान्तिवृत्ते अस्ति, पूर्णिमायां यत्र सूर्यः अस्ति ततः आशीत्यादिक 100 अंशान्तरे अत्र चन्द्रः, अत्र पश्यन्तु, अत्र चन्द्रः अस्ति, अत्र सूर्यः अस्ति, अत्र चन्द्रः। अनयोः मध्ये 180 डिग्री डिफरेंस बिटवीन द डिफरेंस मून और सन is 180. 180 degree difference is between the sun and moon. तो अनयोः मध्ये षड्भान्तरं, षड् राशीनाम् अन्तरम्। अनेनैव चन्द्रबिम्बस्य पूर्णत्वं। यदि चन्द्रबिम्बस्य पूर्णत्वं न दृश्यते तदा चन्द्रग्रहणम्। अत्र पश्यन्तु एकवारं। पातस्य कालमस्ति ग्रहाणां दक्षिणोत्तरे। दक्षिणोत्तरविक्षेपः कथम् अत्र दृश्यते? क्रान्तिवृत्तात् चन्द्रविमण्डलं तु उत्तरे, तर्हि परमक्षेपः किमस्ति? अनयोः मध्ये परम अन्तरं किं भवितुमर्हति? एतद् कङ्कणम् अस्ति, क्रान्तिवृत्तं सूचयति।
एतद् कङ्कणम् अस्ति, तद् चन्द्रविमण्डलं, तदा अनयोः मध्ये परमन्तरं भवति मध्ये। अत्र अन्तराभावः, अत्रापि अन्तराभावः, परन्तु परमन्तरं भवति मध्ये, मध्ये परमन्तरमस्ति, अत्र परमन्तरमस्ति। तदा यदि अत्र परमन्तरमस्ति, परमन्तरं मध्ये अस्ति अनयोः मध्ये, तदा परमन्तरं किम् अस्ति? चन्द्र सूर्यबिम्ब चन्द्रबिम्बयोः परमन्तरं किम्? मध्यमाधिकारे अन्तिमेषु त्रिषु श्लोकेषु उक्तम्। चन्द्रस्य 270 कला सार्धचतुरंशात्मकम्। अर्थात् अत्र पश्यन्तु ध्यानेन, आकाश दर्शनस्य अयम् उपक्रमः महद् उपयोगी। यदि वेदस्य ज्ञानं क्रियते तदा एतस्य ज्ञानं विना वेदस्य कदापि न भवितुमर्हन्ति। यतोहि ये ग्रहाः अस्माभिः साध्यते ते सत्यम् अस्ति न वा तद्विषयकं ज्ञानम् अस्माकं पार्श्वे नास्ति मित्राणि। परन्तु आकाशः तु अस्ति एव। आकाशे चन्द्रस्य स्थितिः अपि अस्ति, सूर्यस्य स्थितिः अपि अस्ति। अनयोः स्थितिम् अवलोक्य तस्य ज्ञानं भवितुमर्हन्ति। यथा दीपावली उत्सवे बहवः बहुत्र कलह जाताः, अस्मिन् दिने दीपावली भवतु, अस्मिन् दिने दीपावली भवतु। यदा अमान्त भवति तस्मिन् दिने एव दीपावली भवेत्, बलाधिक्यं भवेत्, तत्रैव तस्य प्रभावः भवत्येव तत्सम्बन्धि। यतोहि यदि चन्द्रस्य सम्यक् ज्ञानं भवति, चन्द्रस्थितेः सम्यक् ज्ञानं भवति, चन्द्रबिम्बस्य सम्यक् ज्ञानम् अस्ति, सम्पूर्णं बिम्बम् अस्ति न वा, बिम्बस्य अभावः अस्ति न वा, कस्यां दिशि बिम्बः अस्ति, तेनैव सम्यक्तया ज्ञानम्। अत्र पश्यन्तु, क्रान्तिवृत्तात् 270 कलामितम् अन्तरमस्ति चन्द्रविमण्डल क्रान्तिवृत्तयोः मध्ये। अर्थात् सूर्य यत्र, अत्र पश्यन्तु एकवारम्, अत्र पश्यन्तु। हाँ जी सागर जी, इधर ध्यान दीजिए। नहीं लठ रखा देख लो, मार खा जाओगे आज, बता दिया। इधर ध्यान दो, इसमें सूर्य घूम रहा है। अस्मिन् वित्ते सूर्य भ्रमति, अस्मिन् वित्ते भ्रमति चन्द्रः। तर्हि अनयोः वृत्तयोः अन्तरं किम्? अनयोः वृत्तयोः परम अन्तरं मध्ये अस्ति, तद् अन्तरं भवति ऊपरी सार्धचतुर अंशात्मक। अरे 4 अंश 30 कला का अंतर होगा दोनों के बीच में। आकाश में, आकाश को बांध दिया। देखिए चंद्रमा की हिम्मत नहीं है इससे दूर चला जाए, चंद्रमा की औकात नहीं है, सबसे ज्यादा दूर चंद्रमा ही जा सकता है। चंद्रमा की हिम्मत नहीं, क्योंकि आकाश ने बांध दिया है। ये ब्रह्मा ने बंधवाया है, ब्रह्मा ने सिस्टम बना दिया। ब्रह्मणा यद सिस्टम प्रतिपादितम तस्मिन् सिस्टम मध्ये किम चंद्रस्य कृते विमंडलम चिन्हितम इतः एव गंतव्यम, इतः एव गंतव्यम। अतः यदि आवर्षे नाम यदि 6+300 दिवसे आवर्षे प्रतिदिनं यदि चंद्रस्य दर्शनं क्रियते, प्रायः चंद्रस्य दर्शनं प्रतिदिनं भवति न वा, तद् चिन्तनीयम्। परन्तु यदि क्रियते चेत् तदा चन्द्रविमण्डलस्य सम्यक् ज्ञानं भवितुमर्हति। इतः एव चन्द्रः गच्छति इति उद्घोष्यते। तर्हि छति गत्वा ऑन द फ्लोर भूत्वा तत्र एतेषां स्थापनं भवेत्। कील गाड़िए, आज जहां चंद्रमा दिखा कील गाड़िए, एक प्लेन शीट लीजिए, वहां कील स्थापनीय। तदा पश्चिमायां दिशि अपि कील स्थापनीयं, यत्र अस्तकाले चंद्रः सूत्रं बद्ध्वा पश्चिमायां दिशि अपि सूत्रं स्थापनीयं। श्वः अपि तद्वत् करणीयं। यदि प्रत्येकस्मिन् दिवसे तथा क्रियते तेन एव वेदस्य ज्ञानं भवितुमर्हति। अन्यथा ये केऽपि ग्रहाः अस्माभिः यत्र साधिताः क्रियन्ते, सूर्यादिग्रहाः, ते स्पष्टाः भवन्ति न वा, तद्विषये सम्यक् ज्ञानं कदापि न भवति।
अतः पश्यन्तु एकवारं चन्द्रस्य कियद् परमन्तरमस्ति 4°30' इत्युक्ते 270 कला। चंद्रमा 270 कला से ज्यादा नहीं जा सकता क्रांतिविद से, चाहे कहीं पर घूमे, चंद्रमा कहीं रहे, अत्र अंतरमेव नास्ति, विक्षेप नास्ति। तो राहु के जितना जब चंद्रमा होगा तो कैसे विक्षेप हो जाएगा? पात में ही चंद्रमा है, सूरज नहीं है। सूर्य से स्थानम कुत्रपि भवति, परंतु यदि चंद्र स्पष्ट तुल्य चंद्र स्पष्ट तुल्य यदि राहु स्पष्ट स्यात् तदा किं कर्तव्यम? तदा अनयोः स्थिति पाते, अनयोः स्थिति नाम पाता तो पाते अस्ति एव, चंद्रः अपि पाते, अतः तस्य विक्षेपः नास्ति। तदा एतस्य महदुपयोगिता वर्तते फलित ज्योतिषे। किम? युद्धं प्रचलति ग्रहाणां। किं प्रचलति? युद्धं। युद्धम युद्धं कदा कस्य संज्ञा युद्धं? यदि संहितायाम् एतस्मिन् विषये उच्यते तर्हि अत्र ध्यानेन चिन्तनीयं। युति फल कथम ज्ञायते? युति कंजक्शन ऑफ द बोथ प्लैनेट्स और 3 or more than 3 planets. कंजक्शन फलम किम अस्ति? आउटपुट ऑफ द कंजक्शन प्लैनेट कंजक्शन्स। तदा एतस्मिन् विषये उच्यते, किम् उच्यते? सूर्येण सह यः कोऽपि ग्रहः अस्ति, सूर्येण सह यः कोऽपि ग्रहः अस्ति तदा अस्तंगतं भवति चंद्रं विहाय। टिप्पणी पुस्तिकायां लेखितुं शक्यते, तद् तस्य कृते अवसरः मया दीयते। अत्र किमपि टिप्पणी पुस्तिकायां लिखित्वा तर्हि सम्यक्तया लेखनीयं, पुनः नोट्स् निर्माणं कृत्वा मम पार्श्वे सर्वादौ प्रेषय। यदि कुत्रचित् त्रुटिः अस्ति चेत् अहं वक्ष्यामि, तदा तं त्रुटिं परिमार्ज्य समूहे प्रेषयतु। ये कोऽपि समूहे सन्ति जिज्ञासवः, परन्तु तेषां पार्श्वे तथा स्थितिः नास्ति, कथं ज्ञानं प्रचलति तद् नास्ति तेषां। यदि नोट्स् इत्यादि नाम निर्माणं कृत्वा यदि समूहे प्रेष्यते चेत् तदा सकारात्मक परिवर्तनं भवति सर्वत्र। अतः निर्माणं कृत्वा सर्वादौ मम पार्श्वे प्रेषणीयम्। यदि कुत्रचित् त्रुटिः अस्ति चेत् तदा परिमार्जयामि, तदा परिमार्ज्य एव तत्र समूहे प्रेषणीयम्। अत्र पुनः एकवारं शृण्वन्तु। अत्र ग्रहयुद्धविषये चर्चा भवति। ग्रहयुद्धस्य कृते त्रिधा स्थितिः, थ्री टाइप्स ऑफ ग्रहयुद्ध। सूर्येण सह युद्धं लिखतु, सूर्येण सह युद्धं, तस्य संज्ञा युद्धं न दीयते। सूर्येण सह यदि ग्रह अस्ति चेत् तदा अस्तंगत भवति। सूर्येण सह, अरे सूर्य और चंद्रमा, सूर्य और बाकी ग्रह जब ऊंचे के जितने होंगे तो उनको कहेंगे कि इनका अस्त हो गया है, मंगल अस्त हो गया है, बुध अस्त हो गया। उसका डिग्री है, मैं बताऊंगा, एक बार ध्यान से सुने। पहले 3 तरह के युद्ध होते हैं, उन युद्धों में 2 तरह के युद्धों को अलग नाम देते हैं, एक को युद्ध का ही नाम देते हैं। तर्हि त्रिधा युद्धम अस्ति। सूर्येण सह यदि ग्रह अस्ति, सागर जी, यह ग्रह सूर्येण सह अस्ति, सह अस्तंगत भवति, अस्त हो जाएगा, अस्तंगत भवति। परंतु चंद्र यदि सूर्येण सह अस्ति, सूर्येण सह यदि चंद्र अस्ति तद्वतेव पातः। ध्यानेन शृण्वन्तु। सूर्येण सह चंद्र अस्ति तदा अस्तंगत भवति, परंतु यदि तत्रैव पातः, तत्रैव राहु, अर्थात सूर्य चंद्र राहु एकस्मिन्नेव राश्यंश कला विकलायाम अस्ति, तदा ग्रहणं कुंडलीं दृष्ट्वा उच्यताम्, उद्घोष्यताम्, अरे ग्रहणे अस्य जातकस्य जन्म अस्ति भो। किमर्थं ग्रहणे? कस्मिन् ग्रहणे? यतो हि सूर्यचन्द्रयोः संगमः तु अमायामेव, सूर्यचन्द्रयोः संगमः तु अमायामेव।
परंतु चंद्रग्रहणं कदा, यदा पूर्णिमायां राहु राहु राहुवत् चंद्रः, यथा राहु स्पष्ट है तद्वत् चंद्रः, वा केतु स्पष्टवत् चंद्रः, यदि केतु स्पष्टवत् चंद्रः इतोपि राहुवत् सूर्यः स्यात्। अब कहा कि दोनों पातों ने सलाह कर ली, एक ने कहा तुम चंद्रमा को पकड़ो, दूसरे ने कहा मैं सूर्य को पकड़ता हूं। यदि सूर्येण सह राहु केतुश्च स्यात्, अपरेण अपर नाम चंद्रस्य सह यदि चंद्रः भवति, चंद्रः राहुणा सह वा केतुवेन सह यदि अस्ति चेत् तदा चंद्रग्रहणं भवितुमर्हन्ति। परन्तु तत्रापि अंशाः अपि दर्शनीया। केवल अनयोः एकस्मिन् राशौ दर्शनेन एव तस्य सम्यक् ज्ञानं भवितुं नार्हति, परन्तु तथा भवितुम् अर्हति इति उपस्थापनीयम्। अत्र पुनः एकवारं सूर्येण सह कोऽपि ग्रहः अस्ति चेत् तदा अस्तङ्गत भवति इति सूत्रम्। तर्हि तेषां कृते नियमः अस्ति कदा अस्तङ्गत भवति। यदि सूर्य एकस्मिन् अंशे, चन्द्रः 20 अंशे अस्ति, तदा चन्द्र अस्तम् अस्ति न वा। मेषराशौ सूर्य एक अंशे, सागर जी सूर्यः मेषराशौ एकस्मिन् अंशे, एक अंश पे सूर्य है, 20 अंशे चंद्रः मेषराशौ एव, तदा अनयोः युति भवति। युति है दोनों, तदा अनयोः युति अस्ति, तदा किम् उच्यते, तदा अनयोः युति तो अस्ति, परन्तु चंद्रः अस्तम् अस्ति न वा, तद् प्रश्नः, सः प्रश्नः। चंद्रः अस्तम् अस्ति न वा, तद्विषये भास्कराचार्येण सम्यक्तया उक्तम्। चंदादितः काललवानिरुक्ता, चंदादितः काललवः, लवः नाम अंशाः उक्ताः। आचार्य अहं मार्गे अस्मि, अतः वीडियो किञ्चित् ऑफ इति भविष्यति, अतः इदानीं रेल्वे स्टेशन् मध्ये अस्मि, क्षम्यतां मध्ये डिस्टर्ब् इति कृपया कृतं मया। किम् अंशुल जी, चंदादितः काललवानिरुक्ता, चंदादितः काललवानिरुक्ता, चंदादितः अंशाः, अंशानाम अस्तंगत अंशाः तदुक्ताः। सूर्य यत्र अस्ति ततः केचन अंशाः अग्रे वा पृष्ठे ग्रहः स्यात्, तदा अस्तंगत भवति। लिमिटेशन अत्र दीयते। चंद्रः सूर्यात् वा होमः सूर्यात् कियन्त अंशः अग्रे भवति, तदा अस्तंगत भवति। लिमिटेशन अत्र दीयते। अरे कितने अंश आगे पीछे सूर्य रहेगा, सूर्य से चंद्र आदि ग्रह रहेंगे, अस्त हो जाएंगे, ये बता रहा है। बहुत इंपॉर्टेंट है, कुंडली को देखकर बता सकते हो एकदम से। जन्म पत्रिकाम् अवलोक्य तस्य ज्ञानम् उपस्थापितुं शक्यते। चन्द्रस्य अंशापि दर्शनीया, सूर्यस्य अंशापि दर्शनीया। एतस्मिन् विषये अंशाः लिखन्तु सर्वादौ। अंशाः कति अंशाः? चन्दादितः काललवानिरुक्ता, दश्रेन्दवा शैलभुवश्च शक्राः। दश्रेन्दवः, दशर नाम अश्विनी कुमार, अश्विनी कुमार द्वौ स्तः। देवानां वैद्यः द्वौ स्तः, तर्हि अश्विनौ स्तः। अतः तस्य कृते अश्विनौ कृते दशर शब्दः अपि आयाति। दश नाम द्वि संख्या गृह्यते। इन्दवः, इन्दवः नाम चन्द्रः, अर्थात 12 अंशे सूर्यस्य 12 अंशे अग्रे पृष्ठे वा यदि चन्द्रः स्यात्, तदा अस्तंगत भवति। चन्द्रः यत्र सूर्यः स्थितः, यदि मेषराशौ एक अंशे सूर्यः, मेषराशौ एक अंशे सूर्यः, चन्द्रः 20 अंशे,
तदा चंद्रः अस्तम अस्ति न वा? सागर जी उच्यताम। मेष राशि के एक अंश पे सूरज है और 20 अंश पे चंद्रमा है, तो 12 अंश के अंदर होने पर अस्त हो जाता है, तो चंद्रमा अस्त है कि नहीं? दोनों में कितने अंश का अंतर हुआ? 1 और 20 में कितने अंश का अंतर हुआ? 1 और 20 में 19 नवदश अंशानाम अंतरम। यदि द्वादश अंशेषु अंतरम स्यात् तदा अस्तम भवति, तदा चंद्र अस्तम अस्ति न वा? अरे बोलो गधा, बोल काहे नहीं रहे? बोलो ना, नहीं होगा, अस्त नहीं होगा, डर काहे रहे हो? अस्त्र ही होगा। हाँ, भीतिमान अस्ति एषः, हनुमान जी अस्ति परंतु मम पार्श्वे भीतिं करोति। भीति अहम यत्किमपि वदामि, एषः सागर महोदयः जन्म पत्रिकाम् अवलोक्य विना साक्षात् एव शास्त्रं वदति। मया अनुभूतं साक्षात्। अहम जन्म पत्रिकाम् अवलोक्य यद शास्त्रवचनं श्रावयामि, यत सारभूतं फलं श्रावयामि, एषः केवल व्यक्तिं दृष्ट्वा एव वदति। व्यक्तिं दृष्ट्वा एव वदति। एषः संस्कृते भीति अस्ति इति कारणात् सम्यक्तया न वदति। संस्कृते अपि ज्ञानं भवेत् इति धिया, संस्कृत शास्त्रवचनं तु संस्कृते एव अस्ति, अतः संस्कृते एव शास्त्रं पठनीयम् इति धिया एतस्य कृते मम अनुग्रहः आसीत्, कक्षायाम् आगच्छतु। एतस्य ग्रामे एव वयं कक्षां स्वीकुर्मः। अस्मिन् ग्रामे एव, अस्मिन् मानस नामक ग्रामे एव मानसरोवर नामक तीर्थस्य पश्चिम भागे मंदिरं वर्तते। पूर्वस्यां दिशि तीर्थस्थानं, पश्चिमायां दिशि भवति तद् मंदिरं, देवमन्दिरं वर्तते। अस्मिन्नेव मन्दिरे सभागारे उपविश्य कक्षां स्वीकरोमि। अत्र एतस्य ग्रामे एव अहमस्मि। अत्र पश्यन्तु, यदि सूर्यः यत्र स्थितः तथा अंशा दर्शनीया। यदि मेषराशौ सूर्यः एक अंशे, मीन राशौ चंद्रः 25 अंशे। पुनः एकवारं ध्यानेन शृण्वन्तु, परीक्षामि। प्रश्नः अस्ति, समेषां कृते प्रश्नः अस्ति। मेषराशौ सूर्यः एकस्मिन् अंशे, चंद्रः अस्ति मीन राशौ 25 अंशे, तदा चंद्रः अस्तम अस्ति न वा? अस्ति अस्ति। किमर्थम्? 30 minus 25 5 degrees और plus 1 6 degrees, yes. अंतरम 12 degrees Yes. चाहिए। It is Yes, within the 12. excellent आचार्यः। तर्हि अनयोः मध्ये मीनराशौ वस्तुतः चंद्रः, मेषराशौ सूर्यः, परन्तु कति अंशाः अवशिष्टाः मीनराशेः? 5 अंशाः अवशिष्टाः। तदा 5 अंशाः मीनराशेः, 1 अंशः मेषराशेः। 6 अंशानाम् अन्तरमस्ति चन्द्रसूर्ययोः मध्ये। यस्मिन् राशौ सूर्यः अस्ति ततः प्राक् राशौ चन्द्रः दृश्यते, परन्तु अस्तं भवति। अतः सूर्येण सह एषः ग्रहः अस्ति, तेनैव कारणेन अस्तमेव तस्यापि कल्पना अत्र निरस्तं भवति। यत्र सूर्यः ततः प्राक् वा अग्रिम राशौ चन्द्रः वा अन्य ग्रहाः सन्ति, तदा अस्तङ्गत भवति, तदपि अत्र असत्यतां याति। यतोहि अत्र साक्षात् एव अस्माभिः अनुभूतः, दृष्टः च, गणितेन प्राप्तः। मीन राशि के 25 अंश पे चंद्रमा, मेष राशि के 1 अंश पे सूर्य, दोनों के बीच में 6 का अंश का अंतर हुआ। 12 अंशानां यदि अंतरम स्यात्
तदा अस्तं भवति। तदा अत्र चन्द्रः अस्तं भवति। यदि सूर्य चन्द्रयोः मध्ये यदि द्वादशांशानाम् अंशात् अंशेभ्यः अधिकम् अन्तरं स्यात् तदा अस्तं न भवति। चन्द्रस्य कृते दश्रेन्दवा शैलभुवः, शैल नाम पर्वत, अद्रि, सप्त अद्रि भवति। शैलभुवः, भुव नाम भूमि एकः, तदा अंकानां वामतो गति इत्यनेन सप्तदश। भौमक कृते चन्द्रस्य कृते द्वादश अंशानाम् अग्रे पृष्ठे वा अस्तं भवति। चन्द्रस्य भौमस्य कृते सप्तदश अंशानाम् अग्रे पृष्ठे वा स्थितिः स्यात् तदेव अस्तं भवति। यदि भौम स्पष्टः सूर्य स्पष्टः अनयोः अन्तरं यदि सप्त अंशेभ्यः न्यूनं स्यात् तदा भौमः अस्तं भवति। यदि अंशाः अधिकाः भवन्ति तदा अस्तं न भवति। अग्रे बुधस्य कृते दश्रेन्दवा शैलभुवश्च शक्राः। स्मरणे कदाचित् विस्मृति भवति, पुनः एकवारं श्रावयामि, कदाचित् स्मरणे आगच्छति एव। यतोहि शास्त्राणां कदापि कण्ठस्थीकरणं मा भवतु इति मया अनुभूतम्। शास्त्राणां केवलम् आवृत्ति पुनः पुण्येन आवृत्तिः करणीया, न तु कण्ठस्थीकरणम्। यतोहि करत करत अभ्यासके जड़वती होत सुजान, रसरी यावत जावत है सिल पर पड़त निशान। ये मंदमतिनः मम सदृशाः मम मतिमान ये सन्ति, तेषां कृते अपि आवृत्ति यदि भवति चेत् तदा बुद्धौ तीक्ष्णता अनुभूयमानः भवति एव। पुनः पुण्येन आवृत्ति भवेत्। अतः शास्त्राणां कदापि कण्ठस्थीकरणं मा भवतु। वेद वेदांगानां कृते एक नियमः अस्ति, स च कः नियमः। नियमः अस्ति एतेषां शास्त्राणां वेद वेदांगानां केवलं पुनः पुण्येन आवृत्ति करणीया, पारायणं भवेत् शास्त्राणां, तेनैव सम्यक् ज्ञानं भवितुम्। यदि कण्ठस्थीकरणं यदि क्रियते चेत् तदा कण्ठस्थीकरणं क्रियते चेत् तदा विस्मरणं भवत्येव। यदि आवृत्ति क्रियते, आचरणं क्रियते, तदा तदा कदापि विस्मरणं न भवति। अत्र पश्यामः एतस्य श्लोकस्य कण्ठस्थीकरणम् अस्ति वा अन्यत्। चन्दादितः काललवानियुक्ता दश्रेन्दवा शैलभुवश्च शक्राः, इन्द्र शक्राख चन्द्रातिथयः क्रमेण। किम् आवृत्ति सर्वशास्त्राणां रिपुदमनजी कुल्लुतः समागताः। एतेषां पार्श्वे एव मनाली वर्तते। मनाली मनूनां यत्र आलयं वर्तते, मनाली तस्य नाम अस्ति। मनु यत्र आगतः तस्य संज्ञा भवति मनाली। एतेषां निवासस्थानं यत्र वर्तते माँ भेखली द्वारम् एतेषां गृहस्य पार्श्वे वर्तते। तेषां सम्मुखे एव बिजली महादेव वर्तते। तेषां सम्मुखे बिजली महादेव स्थानं वर्तते, यत्र जालंधर हतः भगवान शंकरस्य शूलेन सः जालंधर नामक राक्षसः तत्र हतः। यत्र स्थानं वर्तते बिजली महादेव, तत्र नवनीतस्य शिवलिंग वर्तते। नवनीतस्य मक्खन का शिवलिंग है, मक्खन का तत्र। अस्तु, तत्र किमस्ति? चन्दादितः काललवानियुक्ताः दश्रेन्दवा शैलभुवश्च शक्राः। शक्रः नाम इन्द्राः। यतोहि मनवः यावन्तः मनवः तावन्तः एव इन्द्राः। साम्प्रतम् इन्द्रं प्रचलित पुरन्दर नामक वैवस्वत नामक मन्वन्तस्य इन्द्रस्य नाम वर्तते
कस्य नाम वर्तते? ध्वनि श्रूयते वा? अत्र हरि ओम्, श्रूयते वा? श्रूयते? अस्तु। आमाम् दशेन्नवाश्च शक्राः, शक्राणाम् इन्द्राः चतुर्दश इन्द्राः भवन्ति। इन्द्रशब्देन शक्रशब्देन चतुर्दशसङ्ख्यायाः ग्रहणम्। अत्र वैवस्वत नामक मन्वन्तं प्रचलति। एतस्य इन्द्रः कः? यस्य आवाहनेन वृष्टिः भवति स कः? स भवति पुरन्दर नामक इन्द्रः। तर्हि शक्रः शब्देन चतुर्दश, अतः बुधः अग्रे पृष्ठे वा चतुर्अंशेषु यदि स्यात्, सूर्यस्य चतुर्अंशेषु अग्रे पृष्ठे वा बुधस्य स्थितिः स्यात्, तदा बुधः अस्तङ्गत भवति। दशरेन्दवा शैलभुवश्च शक्राः खचन्द्रा खच तदा दशरेन्दवा शैलभुवश्च शक्राः खचन्द्रा भवति। शुक्रस्य जीवस्य कदाचित् स्मरणे नागच्छति, शब्दः आगच्छति एव, परन्तु खचन्द्रः नाम शुक्रस्य कृते खचन्द्रः। रिपुदमन जी पंचस्वरा अस्ति वा सन्निकषे? रिपुदमन जी पंचस्वरा अस्ति वा? न गुरुजी, अनुष्ठानमध्ये अस्ति मनालितः। अस्तु, अनुष्ठाने अस्ति, चिन्ता नास्ति। पंचस्वरायां तत्र सूर्यमुक्ता उदीयन्ते यत्र लिखिता तत्रैव एतस्य उल्लेखः। अस्तु, पुनः एकवारं पश्यामि। खचन्द्रा शक्राः खचन्द्रा तिथयः क्रमेण। तर्हि खचन्द्रः नाम खा नाम शून्य, चन्द्र नाम एकः, दश अंशाः। सूर्य यत्र अस्ति ततः दश अंशे अग्रे पृष्ठे वा यदि शुक्रः स्यात् तदा अस्तङ्गत भवति। शनि पंचदश अंशे अग्रे पृष्ठे वा भवति तदा अस्तङ्गत भवति शनिग्रहस्य। एवमेव जीवस्य किमस्ति? दशरेन्दवा शैलभुवश्च शक्राः। शक्र नागच्छति, स्मरणे नागच्छति। अस्तु, बुध शुक्रयो द्विहीनाः वक्रगयो द्विहीनाः। यदि बुधः वक्री स्यात्, बुधः शुक्रश्च वक्री स्यात्, तदा तयोः कृते विशेष नियमः अत्रापि। यदि बुधः वक्री अस्ति तदा द्वि अंशाः विहीनी क्रियते। बुधस्य अंशाः भवन्ति चतुर्दश अंशाः। चतुर्दश अंशेषु अंकद्वयम् अत्र विशोधनीयम्, अर्थात् द्वादश अंशानाम् अन्तरं यदि अग्रे पृष्ठे वा भवति तदा बुधः अस्तङ्गत भवति। यदि सूर्यबुधयोः कृते अन्तरं त्रयोदश अंशानाम् अस्ति, यदि बुधः वक्री अस्ति, सूर्य त्रयोदश अंशानाम् अस्ति, तदा बुधः अस्तङ्गत न भवति। यतोहि बुधः वक्री अस्ति। द्वि अंशाः विशोध्यन्ते, बुधस्य कृते शुक्रस्य कृते अपि। तदा अनयोः कृते अंशद्वयं विशोधनीयं यदा वक्रस्य ज्ञानं क्रियते। तदा किम्? एतस्मिन् विषये अस्तङ्गत इत्यस्य ज्ञानं भवति सूर्येण सह। चन्द्रेण सह किम् अस्ति? चन्द्रेण सह समागमः, सम्यक् आगमः, समागमः। चन्द्रेण सह यदि ग्रहः स्यात्, चन्द्रेण सह भौमादि पंचतारा ग्रहः स्यात्, तदा समागमः भवति इति उद्घोष्यते। सूर्येण सह अस्तङ्गत भवति, चंद्रेण सह समागमः। अरे चंद्रमा मंगल एक साथ बैठे हैं तो समागम कहेंगे उसको युति नहीं, समागम है, वो समागम है। परंतु
सूर्येण सह किम् अस्ति? सूर्येण सह अस्तङ्गत भवति, चन्द्रेण सह समागमः। परन्तु पञ्चताराग्रहाणां यदि एकस्मिन् राशौ एव स्थितिः स्यात्, यथा भौमः मङ्गलः यत्र स्थितः तत्रैव बुधः स्यात्, तदा ग्रहयुद्धं प्रचलति। केवल पञ्चताराग्रहाणामेव युद्धं भवति, न तु सूर्यस्य चन्द्रेण सह युद्धः। ग्रहयुद्धप्रकरणे परिसङ्गातायां ग्रहयुद्धाधिकारः अध्यायः तत्र वर्तते, तद् पठनीयम् एतस्मिन् विषये फलितार्थम्। अत्र अस्माभिः किम् अस्तङ्गत कदा भवति, मार्गी कदा भवति, वक्री कदा भवति, तद्विषयकं ज्ञानम् अत्र मया उपस्थापितं। वस्तुतः एतस्य प्रयोजनमस्ति, यतोहि वेदेन यदि ग्रहाणां स्पष्टीकरणम् अस्माभिः कृतं, परन्तु वेदेन तस्य ज्ञानं न भवति। वेद कथं क्रियते, वेदस्य कृते के नियमाः? यदि क्रान्तिवृत्तस्य निर्माणं क्रियते, चन्द्रविमण्डलस्य अपि निर्माणं क्रियते, तदा अनयोः मध्ये यदि सार्धचतुरञ्चानाम् अन्तरं नास्ति, तदा अनयोः वृत्तयोः स्थितिः समीचीनं नास्ति। अतः अनयोः मध्ये परमन्तरं 270 कलायाः दातव्यम्। यदि प्रोजेक्ट निर्माणं क्रियते, यन्त्रनिर्माणं क्रियते, एवमेव भौमस्य कृते 90 कला, यदि क्रान्तिवृत्तं यत्र अस्ति ततः 90 कला अन्तरे एव भौमवृत्तं, भौमविमण्डलं, दक्षिणे उत्तरे अपि तद्वदेव परमन्तरम् उक्तं। परन्तु मध्ये अन्तरं तत्र उक्तं, किञ्चित् अधिकं न्यूनं वा भवितुम् अर्हति स्पष्ट विक्षेप ज्ञाने। स्पष्ट विक्षेपस्य ज्ञानाय किञ्चित् इतः किञ्चित् अधिकं न्यूनं वा भवितुम् अर्हति। एतावत्पर्यन्तं किमस्ति, यत्किमपि अस्माभिः आस्वादितं तद् वस्तुतः महत्त्वं पूर्णं वर्तते। अत्र यद् हयसन्धिने चित्रम् अस्माभिः दृष्टं, तस्मिन् विने पुनः एकवारं होम्वर्क् दीयते, तं दृष्ट्वा आगच्छतु। तत्र उत्तरदोषः अस्ति। तत्र मया यद् चित्रं प्रेषितं, चित्रं प्रेषयामि, कक्षायां समूहे प्रेषयामि, चिन्ता मास्तु। तत्र दोषः कः, तद् उपस्थापनीयं। श्वः एकवारं पठित्वा, यतोहि सूत्रं मया उपस्थापितं हयस्तन्दिने। ग्रहं संशोध्य मन्दोच्चात्, शीघ्रोच्चात् विशोध्य च। शीघ्रोच्चात् ग्रहस्थानं विशोधनीयं, मध्यम ग्रहस्थानं विशोधनीयं, तदा शेषं केन्द्रं पदं तस्मात्। शेषस्य संज्ञा केन्द्रं भवति। शीघ्रोच्चात् ग्रहस्थानं विशोधनेन भवति मन्दोच्चात् ग्रहस्थानं विशोधनेन भवति केन्द्रं। शीघ्रोच्चात् स्थानं विशोधनेन भवति शीघ्रकेन्द्रम्। एतत् मया उपस्थापितं, परन्तु चित्रे यथा उपस्थापितं तद् त्रुटियुक्तः इति मया अनुभूतम्। चित्रम् उपस्थापयामि, समूहे प्रेषयामि, तं दृष्ट्वा एव तस्य चिन्तनं करोतु। उत्तरदोषः अस्ति, स्वः एतस्मिन् विषये कक्षा भविष्यति। अत्रैव विरम्यते। यदि कक्षायाः समाप्ति पश्चात् यदि प्रश्नः अस्ति चेत् तदा प्रश्नानां समाधानमपि अद्य ददामि। हरि ओम्। सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। यदि प्रश्न